अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता घृणीये बीजम् सूर्यगुं शक्तिः आदित्यों कीलकम् मम आदित्यप्रसादसिद्ध्यर्थे स्तोत्रमन्त्रम् जपे विनियोगः। गृणिः पातु शिरोदेशम् सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुतिम् पातु दिवाकरः घ्राणम् पातु सदा भानुः मुखम् पातु सदा रविः जिह्वाम् पातु जगन्नेत्रः कण्ठम् पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयम् पातु भानुमान् मध्यम् पातु सुसप्ताश्वो नाभिम्